बोलो अंगारक भगवान की जय। आप सभी सनातनियों को आज आश्विन मास शुक्ल पक्ष त्रयोदशी मंगलवार के दिन प्रातःकालीन नमन। आज आपके सम्मुख भगवान मंगल देवता, जिन्हें कई नामों से जाना जाता है, जिनका एक नाम है अंगारक, तो उन्हीं मंगल भगवान अंगारक भगवान को प्रसन्न करने के लिए आप और हम सभी मिलकर अंगारक कवच का 11 बार मिलकर हम सभी लोग पाठ करेंगे। आइए आप सभी और हम सभी मिलकर अंगारक स्तोत्र से, अंगारक कवच से भगवान मंगल जी को प्रसन्न करें। ओम श्री गणेशाय नमः। श्री अंगारकाय नमः। अथ अंगारक कवचम्। ओम अस्य श्री अंगारक कवचस्य कश्यप ऋषिः अनुष्टुप छन्दः अंगारको देवता। अंगारक देव प्रीत्यर्थे पाठे विनियोगः। ध्यानम्। रक्तांबरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरस्य शूली सदा मम स्याद्वरदः प्रशान्तः। अथ अंगारक कवचम्। अंगारकः शिरो रक्षेत् मुखं वै धरणीसुतः। स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गस्य हृदयं पातु रोहितः। कटीं मे ग्रहराजस्य मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यन्यानि च अङ्गानि रक्षेन्मे मेषवाहनः। यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम्। सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभम्। भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनम्। रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अंगारकः शिरो रक्षेत् मुखं वै धरणीसुतः। स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गस्य
हृदयं पातु रोहितः कटिं मे ग्रहराजस्य मुखं चैव धराशुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेन्मे मेषवाहनः यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनम् रोगबन्धविमोक्षं च सत्यमेतन्न संशयः अंगारकः शिरो रक्षेत् मुखं वैधरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गस्य हृदयं पातु रोहितः कटिं मे ग्रहराजस्य मुखं चैव धराशुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेन्मे मेषवाहनः यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनम् रोगबन्धविमोक्षं च सत्यमेतन्न संशयः अंगारकः शिरो रक्षेत् मुखं वैधरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गस्य हृदयं पातु रोहितः कटिं मे ग्रहराजस्य मुखं चैव धराशुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि च अङ्गानि
रक्षेन्मे मेषवाहनः यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम् सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनम् रोगबन्धविमोक्षं च सत्यमेतन्न संशयः अंगारकः शिरो रक्षेत् मुखं वैधरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गस्य हृदयं पातु रोहितः कटिं मे ग्रहराजस्य मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेन्मे मेषवाहनः यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम् सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनम् रोगबन्धविमोक्षं च सत्यमेतन्न संशयः अंगारकः शिरो रक्षेत् मुखं वैधरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गस्य हृदयं पातु रोहितः कटिं मे ग्रहराजस्य मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेन्मे मेषवाहनः यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम् सर्वरोगहरं चैव
सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनम् रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अंगारकः शिरो रक्षेत् मुखं वैधरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गस्य हृदयं पातु रोहितः कटिं मे ग्रहराजस्य मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेन्मे मेषवाहनः यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम् सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनम् रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अंगारकः शिरो रक्षेत् मुखं वैधरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गस्य हृदयं पातु रोहितः कटिं मे ग्रहराजस्य मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेन्मे मेषवाहनः यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम् सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनम् रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अंगारकः शिरो रक्षेत्
मुखं वैधरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गस्य हृदयं पातु रोहितः कटिं मे ग्रहराजस्य मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेन्मे मेषवाहनः यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनम् रोगबन्धविमोक्षं च सत्यमेतन्न संशयः अंगारकः शिरो रक्षेत् मुखं वैधरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गस्य हृदयं पातु रोहितः कटिं मे ग्रहराजस्य मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेन्मे मेषवाहनः यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनम् रोगबन्धविमोक्षं च सत्यमेतन्न संशयः अंगारकः शिरो रक्षेत् मुखं वैधरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा
वक्षः पातु वराङ्गस्य हृदयं पातु रोहितः कटिं मे ग्रहराजस्य मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेन्मे मेषवाहनः यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम् सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनम् रोगबन्धविमोक्षं च सत्यमेतन्न संशयः।